गणाष्टकम् एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं श्रीकृष्णार्जुनतनं नागयज्ञोपवीतिनं बालेन्दुविलसन्मौलिं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः भक्तप्रियं मदोन्मत्तं वन्देऽहं गणनायकं चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकं गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकं मूषिकोत्तम आरुष्य देवासुरमहाहवे ज्योतकामं महावीर्यं वन्देऽहं गणनायकं यक्षकिन्नरगन्धर्व सिद्धविद्याधरैः सदा तोयात्मानं महोत्मानं वन्देऽहं गणनायकं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं गणाष्टकमिदं पुण्यं भक्तितो यत्पठे नरः विमुक्तः सर्वपापेभ्यो रुद्ररोगं सहर्षिति।